ओम सर्वेभ्यः श्रोतृभ्यः नमः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे अस्माभिः यद्यत् पठितं तदेकवारं स्मरामः। वयं सर्वसमासान्तप्रकरणे स्मः। सर्वसमासान्तप्रकरणस्य प्रथमः पाठः गतपाठः प्रवृत्तः। तत्र अस्माभिः ऋक्पूरब्धूः पथामानक्षे इति सूत्रम् आरब्धं वर्तते। तस्य च ऋगाद्यन्तस्य समासस्य अप्रत्ययः अन्तावयवः स्यात् अक्षेयाधूः तदन्तस्य तु न इति सूत्रार्थः दृष्टः। अर्धर्चः इत्यादीनि उदाहरणानि साधितानि। तत्र अर्धर्चः इत्यादीनि उदाहरणानि, अर्धर्चः इति अनृचः बह्वृचः इत्यादीनि उदाहरणानि तावत् ऋगन्तस्य समासस्य भवन्ति। अपि च पुर इति द्वितीयः शब्दः सूत्रे पुर इति तदन्तस्य च उदाहरणम् अस्माभिः विष्णुपुरम् इति दृष्टम्। अप् इति जलवाचकान्तस्य शब्दस्य उदाहरणं विमलापंसरः इति अस्माभिः दृष्टं। ततः परं द्वीपम् इत्यस्य उदाहरणस्य साधनाय ईत्वविधानस्य भवति अपेक्षा इति कृत्वा तत्र षष्ठाध्यायस्थं सूत्रं द्व्यन्तरोपसर्गेभ्योपईत् इति आरब्धं वर्तते। तत्र सूत्रस्य अर्थः च अस्माभिः पठितः। इदानीम् उदाहरणे कर्तव्या अस्ति चर्चा। आम्, उदाहरणं द्वीपम् इति खलु साध्यते। अतः तत्र व्याख्यायामपि अस्माभिः ईत् स्यादिति आदेः परस्य इति परिभाषया आदेः अकारस्य सः ईत् इति आदेशः भवति। ईत् इत्यत्र च तपरकरणं वर्तते। अतः दीर्घ एव ईकारः, दीर्घ एव ईवर्णः अत्र गृह्यते। ततश्च अग्रे उदाहरणं प्रस्तुवन् कथयति व्याख्याता। द्वयोर्गता इति मूले किमुक्तं पश्यन्तु। द्वयोः गताः आपः यस्मिन् इति द्वीपम् इति। एवं रीत्या विग्रहः क्रियते। कस्य शब्दस्य? द्वीप इति शब्दस्य अथवा द्वीपम् इति पदस्य। एवं खलु? नाम तादृशस्थानविशेषं भुवः तादृशभूभागविशेषः यं भूभागविशेषम् उभयतः आपः वर्तन्ते, आपः भवन्ति, नाम जलं भवति इति तद्वीपं भवति इति तत्र विग्रहस्य अर्थः अस्माभिः स्पष्टीकर्तव्यः। अतः द्वयोः पार्श्वयोः नाम भागयोः गताः आपः, गता इत्यत्र शाकल्यलोपः अस्ति, गताः आपः यस्मिन् तद्भवति द्वीपं। तर्हि तत्र अलौकिकविग्रहः भवति द्वि ओस् अप् जस् इति। अग्रे कथयति व्यधिकरणपदो बहुव्रीहिः। बहुव्रीहिप्रकाराः अस्माभिः बहुव्रीहिसमासप्रकरणे पठिताः। तत्र तेषु व्यधिकरणबहुव्रीहिः इत्यपि कश्चन प्रकारः, स च प्रकारः अस्माभिः चक्रपाणिः, कण्ठे कालः इत्यादिषु प्रयोगेषु दृष्टः एव। सामानाधिकरण्यं तु बहुव्रीहौ उक्तमेव, परन्तु तस्य अपवादरूपिणी व्यवस्था व्यधिकरणबहुव्रीहिः इत्यपि भवति
इत्यपि अस्माभिः पठिता। तत्र सप्तमी विशेषणे बहुव्रीहौ इति सूत्रे सप्तमी पदग्रहणद्वारा विषयोऽयं स्पष्टः भवति यत् क्वचित् व्यधिकरणोऽपि बहुव्रीहिः भवति। भवतु सः न अत्रत्यः विषयः मुख्यः परन्तु उदाहरणप्रसङ्गवशात् अत्र चर्चितः अस्माभिः ज्ञातपूर्वः पुनश्च स्मर्तव्यः इति कृत्वा स्पष्टतार्थं स्मर्तव्यः इति कृत्वा व्याख्यात्रा तत्र पठितपूर्वः विषयः स्मार्यमाणः वर्तते। अस्तु, आम्, तर्हि अनेकमन्यपदार्थे इत्यनेन व्यधिकरणबहुव्रीहिः इति समासः प्रवृत्तः। प्रातिपदिकसंज्ञा सुब्लुक् स्थितिः लब्धः। द्वि अप् इति तत्र ततः यण् क्रियते, द्व्यप् इति आयाति। ततश्च सद्यः यण् नास्ति, द्वि अप् इति एव स्थितिः अस्ति। ततः अप् इति प्रत्ययान्तता अस्य समासस्य वर्तते इति कृत्वा तत्र अ इति प्रत्ययः कर्तव्यः। ऋक्पूरब्धूः पथामानक्षे, अतः द्वि अप् अ, तच्च मेलनेन द्वि अप इति भवति। ततः अत्र सवर्णदीर्घः न ईत्वं भवति। केन? जन्तरोपसर्गेभ्योप ईत्। तत्र अपस्य यः अ अस्ति तस्य स्थाने आदेः परस्य इत्यनेन सूत्रेण तत्र अ इति भवति। अतः तत्र स्थितिः जायते द्वि ई प, ततः परं सवर्णदीर्घः। द्वि ई अनयोः सवर्णदीर्घः द्वीप, ततः सु अं द्वीपम् इति रूपं सिद्ध्यति। तर्हि तत्र अपशब्दान्तात् समासात् अप्रत्ययस्य इदम् एकम् उदाहरणं दृष्टम्। अपप्रत्ययान्तात् अप्रत्ययस्य इतोपि उदाहरणमुच्यमानं वर्तते, अन्तरीपम् इति। समीचीनम्। अन्तरीपम् इत्यत्र कथयति, विग्रहं कथयति व्याख्याता किं कथयति? अन्तर्गताः आपः यस्मिन् इति विग्रहः भवति। नाम यस्य द्वीपस्य अन्तः आपः वर्तन्ते अथवा अन्तः गताः वर्तन्ते तद्द्वीपं तद् स्थानविशेषम् उच्यते अन्तरीपम् इति। तद्द्वीपं नास्ति, तद् अन्तरीपम् इत्येव व्यवह्रियते, यत्र आपः अथवा यस्मिन् स्थानविशेषे आपः अन्तः एव प्रविष्टाः भवन्ति इति। अतः अलौकिकविग्रहः कर्तव्यः। अन्तर्, रेफान्तः शब्दः अन्तर् इति। अन्तर् सु अप् जस्। अत्र समासः प्रातिपदिकसंज्ञा सुब्लुक्। अन्तर् अप्, समासान्तः अप्रत्ययः। अन्तर् अप, द्व्यन्तरोपसर्गेभ्योप ईत् इत्यनेन ईत्वम्। अन्तर ईप, मेलनेन अन्तरीप इति सुप्रत्ययः, ततः अं पूर्वरूपं च विधाय अन्तरीपम् इति प्रयोगः सिद्ध्यति। ततः परम् अप इत्यस्य इति समासान्तात् अचः अ इति प्रत्ययस्य समासान्तस्य अन्यदुदाहरणमुच्यते प्रतीपम् इति। प्रतीपम् इत्यस्य विग्रहः कृतः वर्तते। प्रतिकूलाः आपः यस्मिन् इति विग्रहः, एवं खलु? तर्हि प्रकृते प्रतिकूलार्थे प्रति इति शब्दः प्रयुक्तः वर्तते। अतः अलौकिकविग्रहः तत्र प्रति अप्
प्रति अप् जस् अथवा प्रतिसु अप् जस् इति स्वीकर्तव्यः। समासः प्रातिपदिकसंज्ञा सुब्लुक् प्रति अप् समासान्तः अप्रत्ययः प्रति अप् अ द्व्यन्तरोपसर्गेभ्योप ईत् इत्यनेन अप इत्यस्य अकारस्य स्थाने ईत् विधानम् ईत् इत्यस्य विधानम्। अतः द्वि ईप सवर्णदीर्घः नैव द्वि नास्ति प्रति इति अस्ति। तर्हि प्रति ईप इत्यत्र सवर्णदीर्घः प्रतीप सु अं पूर्वरूपादिकं कृत्वा प्रतीपम् इति रूपं सिद्ध्यति। कथयति उपसर्गात् परत्वात् ईत्वं प्रकृते भवति इति। प्रकृते समासः अस्ति वा इति तु चिन्तनीयं। कुतः यद्यपि व्याख्यात्र विग्रहः बहुव्रीहिपरकः एव उक्तः वर्तते। प्रतिकूलाः आपः यस्मिन् तर्हि सत्यं समासः अपि अस्ति, परन्तु ईत्वविधानाय तत्र यद्यदपेक्षितं तेषु अत्र प्रति इत्यस्य उपसर्गत्वमपि अस्ति एव। किं कथयति पश्यन्तु। सूत्रेण किमुक्तं द्व्यन्तरोपसर्गेभ्योप ईत् इति। तर्हि द्वि इत्यस्मात् परस्य अप इत्यस्य उदाहरणम् अप इत्यस्य ईत्वस्य उदाहरणम् अस्माभिः दृष्टं द्वीपम्। अन्तर इत्यस्मात् परस्य अप इति शब्दस्य अकारस्य ईत्वस्य उदाहरणम् अस्माभिः दृष्टम् अन्तरीपम्। इदानीं सूत्रे उक्तं द्वि अन्त उपसर्गेभ्यः नाम उपसर्गेभ्यः परस्य अपि अप इति शब्दस्य तत्र उदाहरणम् अस्माभिः दृष्टमिदानीं प्रतीपम् इति। अतः उपसर्गात् परस्य इदम् उदाहरणं भवति प्रतीपम् इति। तत्र उपसर्गात् परस्य अन्यद् अपि उदाहरणं कथयति समीपम् इति। तत्र एकम् उदाहरणम् अलं खलु। किमर्थं समीपम् इति अन्यदपि उदाहरणम् उपसर्गात् परस्य दीयमानं वर्तते इत्येतत् अग्रे कश्चन विशेषः वक्तव्यः अस्ति सम् इति उपसर्गम् आदाय। अतः अत्र पुनरपि एकम् उदाहरणम् आदौ प्रस्तौति समीपम् इति। कः अर्थः। सङ्गताः आपः यस्मिन् इति विग्रहः भवति। तत्र सङ्गताः इत्यस्मिन् अर्थे सम् इति उपसर्गः प्रयुक्तः वर्तते। अतः तस्य च सम् इति अवशिष्यते। अतः अलौकिकविग्रहः सम् सु अप् जस् समासः प्रातिपदिकसंज्ञा सुब्लुक् सम् अप् अकारप्रत्ययः सम् अप् अ सम् अप इति लभ्यते। सम् अप इत्यवस्थायां सम् इति उपसर्गात् परस्य अप इत्यस्य यः अकारः तस्य अकारस्य स्थाने ईत् इति भवति। अतः सम् ईप मेलनेन समीप सु अं पूर्वरूपादिकं कृत्वा समीपम् इति तत्र रूपं सिद्ध्यति। कथयति उपसर्गात् परस्य उदाहरणान्तरम् इदं नाम उपसर्गात् परस्य अप इति शब्दस्य ईत्वविधानस्य इदम् उदाहरणान्तरं भवति अन्यदुदाहरणं भवति इत्यर्थः। समीचीनं। ततः कथयति अग्रे समापो देवयजनमिति। मूले पश्यन्तु। समापो देवयजनमिति तु समाः आपः यस्मिन् इति बोध्यम्। एवं खलु। समापः इति कश्चन प्रयोगः श्रूयते, तत्रापि ईत्वं कुतः न भवति इत्येतत् तत्र उच्यते समाः आपः इति तत्र विग्रहः कर्तव्यः। तत्र सम् इति उपसर्गः नास्ति, तत्र सम इति अकारान्तः कश्चन शब्दः वर्तते समानार्थपरकः तुल्यार्थपरकः। सः यदि पूर्वपदत्वेन वर्तते तर्हि तस्मात् परस्य तु अप इत्यस्य ईत्वं नोक्तं खलु। केन द्व्यन्तरोपसर्गेभ्योप ईत्। तत्र द्व्यन्तरोपसर्गाः ये परिगणिताः तेषु सम इति शब्दः न दृश्यते। आम् उपसर्गवशात् सम् इति मकारान्तः उपसर्गस्तु दृश्यते, परन्तु सम इति अकारान्तः योऽयं शब्दः
सः न दृश्यते। अतः प्रकृते सम अप् अत्र सवर्णदीर्घः भवति समाप इति भवति। अतः उपसर्गात् आपस्य परकत्वाभावात् ईत्वमपि न भवति इति तत्र मूले उक्तवान्। अस्तु, अग्रे किं कथयति? व्याख्याता एतत् कथं व्याख्याति तत् पश्यामः। श्रुतिरेषा, एषा श्रुतिः वर्तते, श्रुतिवाक्यं श्रुतिवचनं वर्तते इति कथयति अत्र उपसर्गात् परत्वाभावात् ईत्वं नेति भावः। उपसर्गात् परत्वं नास्ति, अतः ईत्वमपि न भवति इत्यर्थः। समीचीनं। सः विषयः स्पष्टीकृत एव अस्माभिः। अग्रे कथयति देवाः ईज्यन्ते अस्मिन् इति देवयजनं भूमिः। देवाः ईज्यन्ते अस्मिन् इति देवयजनं, तद्देवयजनं किं नाम यज्ञभूमिः इत्यर्थः। ईज्यन्ते इत्यत्र यज इति धातुः भवति। तत्र कर्तरि लकारः कर्मणि लकारः वर्तते ईज्यन्ते इति। यजधातुः देवपूजासङ्गतिकरणदानेषु इत्येतेषु अर्थेषु उपयुज्यते। अतः किं कथयति? देवाः इज्यन्ते अर्थात् पूज्यन्ते अस्मिन् इति देवयजनं। देवयजनं भवति देवानां पूजा, यज्ञभूमिः। यज्ञमाध्यमेन देवानां पूजा भवति खलु। तत्र यः तु प्रधानः देवः भवति, चेतनस्वरूपः, सर्वव्यापकः परमात्मा, तस्य अपि वयं तत्र ध्यानपूर्वकं वेदमन्त्राणाम् उच्चारणपूर्वकं वेदमन्त्राणाम् अर्थावगमनपूर्वकं पूजां कुर्मः। पुनः च लौकिकाः वर्तन्ते ये जडाः देवाः, जडभूताः देवाः, यथा अग्निः, वायुः, आकाशः इत्यादयः, तेषां देवानां कृते अपि अग्नौ उत्तमान् पदार्थान् संस्थाप्य समर्पणं। ते देवाः वायवादयः तेपि सर्वदा मालिन्यरहिताः भवेयुः। प्रकृतिमालिन्यम् अस्माभिः उत्पाद्यमानं मालिन्यं तान् तेषु विकारं नोत्पादयेयुः इति कृत्वा तेषां शुद्ध्यर्थं, तेषां संरक्षणार्थं च अस्माभिः तत्र यज्ञकर्म क्रियते। तादृशं तेषां संरक्षणम् अथवा तेषां सर्वदा अपि स्वच्छीकरणं यद् वर्तते, सा एव तत्र वास्तविकी पूजा भवतु नाम सः कश्चन विषयः भिन्नः। तर्हि कथयति देवाः इज्यन्ते अस्मिन् इति देवयजनं, तत्र अर्थात् यज्ञभूमिः इति। तर्हि तत्र कथयति समापः इति पुंस्त्वं छान्दसम् इति। एवं खलु, समापो देवयजनम् इति श्रुतिवाक्ये देवयजनम् इति नपुंसकलिङ्गे श्रूयते, परन्तु तस्य विशेषणं समापः इति तु पुंलिङ्गे श्रूयते। कथमिदम् इति चेत् छान्दसं, दृष्टानुविधिश्छन्दसि भवति। तत्र छन्दसि यथा प्रयोगाः वर्तन्ते तेषां तथैव व्यवस्था भवति। तत्र विशेष्यानुसारं विशेषणं सर्वदा सर्वात्मना भवेदेव इति नास्ति आवश्यकम् इति कथयति अग्रे। भाष्ये तु समापः ईत्वं न इत्युक्त्वा समापं नाम देवयजनम् इत्युदाहृतम्। नाम समापः इत्यत्र ईत्वं न भवति इत्युक्त्वा समापं नाम देवयजनम् इति उदाहरणं तत्र प्रदत्तं वर्तते। प्रकृते एतेन तु मूले श्रुतेः उदाहरणं स्वीकृतं वर्तते इति तत्र भेदं ज्ञापयन्नस्ति। कथयति अग्रे, तत्र समापशब्दः देवयजनविशेष्य वाचि एव विवक्षितः। नाम समापशब्दः देवयजनविषयवाचि एव विवक्षितः वर्तते। क्व? भाष्ये समीपसमृद्धि इति निर्देशात् इति। तत्र अव्ययं विभक्तिसमीपसमृद्धिवृद्ध्यर्थाभावात्यया इत्यादि वर्तते खलु। तत्र समीपशब्दः नैकट्यार्थे प्रयुक्तः,
अतः नैकट्यार्थे समीप इति शब्दः भवति। यद्यपि व्युत्पत्तिगतः अर्थः तु तत्र भवति, सङ्गताः आपः यस्मिन्, सः व्युत्पत्तिगतः अर्थः, परन्तु एषः अर्थः रूढ्या नैकट्यार्थे, एषः शब्दः रूढ्या नैकट्यार्थे उपयुज्यते। अतः समीप इति शब्दः तत्र नैकट्यार्थे, नाम कृत ईत्वः यः समीपशब्दः वर्तते सः नैकट्यार्थे, परन्तु अन्यः यः समापशब्दः वर्तते सः समापशब्दस्तु देवयजनम् इति अर्थविशेषे उपयुज्यते। कथयति समीपसमृद्धिति निर्देशात् समीपम् इति भाष्ये उदाहरणाच्च। भाष्ये तत्र समीपम् इति पृथगपि उदाहरणं प्रदत्तं वर्तते एव। अतः समापशब्दः अपि नैकट्यार्थे भवति इति तु तत्र बुद्धौ न स्थापनीयं। समापशब्दः देवयजनं वाचकं, देवयजनवाचकः एव भवति, अथवा देवयजनवाची एव भवति समाप इति शब्दः। तस्य तु समीपार्थः न मन्तव्यः। कुतः? प्रयोगवशात्। प्रयोगपरिपाटी अस्माकं तथा वर्तते। अस्तु, अग्रे कथयति किमपि मूले स्वप् इति। कः अर्थस्तस्य चेत् कथयति व्याख्याता, शोभनाः आपः यस्य इति विग्रहः इति। तर्हि अत्रापि सु इति उपसर्गात् परः अप् इति शब्दः वर्तते। अप् इति पकारान्तः शब्दः वर्तते। तत्र तु समासान्तप्रत्ययः न भवति। कुतः? अस्माभिः अस्मिन्नेव प्रकरणे कश्चन निषेधः पठिष्यते। न पूजनात् इति समासान्तनिषेधः। तेन अत्र समासान्तप्रत्ययः न भवति। समासान्तप्रत्यये सत्येव तत्र ईत्वमपि भवति। केन? ज्यन्तरूपसर्गेभ्योप ईत्। कुतः? यतः तत्र आपाः इति कृतसमासान्तः निर्दिष्टः वर्तते। अतः कृतसमासान्तस्य एव अपस्य अकारस्य ईत्वं भवति। यत्र समासान्तप्रत्ययः एव नास्ति तत्र अकारस्य ईत्वं न भवति। एवं खलु? अतः तत्र एवं रीत्या एषा व्यवस्था ज्ञातव्या। नाम अत्र समासान्तप्रत्ययः नास्ति, तस्य न पूजनात् इत्यनेन निषेधः कृतः वर्तते। पूजनत्वं च तस्य कथं? शोभनाः आपः यस्य इति उत्तमस्य अर्थस्य करणेन पूजनत्वमपि ज्ञाप्यते। अस्तु, तर्हि अग्रे कथयति अकृतसमासान्तत्वात् ईत्वं न। समासान्तत्वमेव नास्ति तर्हि ईत्वमपि न भवति इत्यर्थः। समीचीनं। ततः अग्रे कथयति स्वपी इति प्रथमाद्विवचनमिदं। स्वप् स्वपी नपुंसकलिङ्गे वर्तते एतत्। एवं खलु? शोभनाः आपः यस्य तत् इति तत्र अन्यपदार्थः नपुंसकलिङ्गे स्वीक्रियते चेत् द्विवचने स्वपी इति प्रयोगः भवति। जगत् जगति जगन्ति इति वत् स्वपत् स्वपी स्वपन्ति इति स्वपत् स्वपी स्वपन्ति एवं जगन्ति जगन्ति इति भवति खलु तत्र। तर्हि स्वप् स्वपी स्वम्पि इति स्यात् बहुवचने। जगन्ति जगन्ति तु तत्र तकारः प्रातिपदिकस्य एव वर्तते। तर्हि अत्र बहुवचने स्वप् स्वपि स्वम्पि स्वम्पि इति स्यात्। शब्दाधिकारस्थ प्रक्रिया हलन्तनपुंसकलिङ्गस्था प्रक्रिया स्मर्तव्या, स्पष्टो भविष्यति विषयः। भवतु नाम। अस्तु, तर्हि एतावदुक्त्वा अग्रे कथयति वार्तिकस्य उपन्यासं करोति। वार्तिकम् एवं वर्तते। किम्? अवर्णान्ताद्वा इति। अवर्णः यस्य अन्ते सः अवर्णान्तः, तस्मात् अवर्णान्तात् पञ्चमी विभक्तेः एकवचनं भवति।
वा इति तत्र अव्ययपदं भवति। इति अन्तिमं पदम् अपि अव्ययपदमेव भवति। वार्तिकस्य अर्थं प्रस्तौति। किं कथयति व्याख्याता? पश्यन्तु। अवर्णान्तात् उपसर्गात् परस्य अपस्य ईत्वं वा वक्तव्यम् इत्यर्थः। एतावत्पर्यन्तम् अस्माभिः उपसर्गात् परस्य यानि उदाहरणानि दृष्टानि, प्रदीपं, समीपम् इत्यादीनि, तत्र सर्वत्र अथवा स्वप् इति स्वपि इति तत्र तु सत्यं, तत्र तु स्वप्स्वपि इति न भवति, यतः तत्र तु न पूजनात् इत्यनेन निषेधः वर्तते। तर्हि प्रदीपं समीपम् इत्यत्र यद् उपसर्गद्वयम् अस्माभिः स्वीकृतं तद् अकारान्तं नास्ति। प्रतीति इकारान्तः उपसर्गः वर्तते। अपि च समीपम् इत्यत्र सम् इति मकारान्तः उपसर्गः वर्तते। अतः तत्र इदं न भवति। किं न भवति नाम विकल्पेन भवति। किम्? ईत्वम् इति। तदेव उदाहरणं पश्यामः। प्रतीपं समीपं सत्यम् इत्यत्रैव वदन् आसम्। अत्र अकारान्तः उपसर्गः नास्ति। प्रति इत्यत्र इकारान्तः उपसर्गः वर्तते, समीपम् इत्यत्र मकारान्तः उपसर्गः भवति। अतः नित्यतया एव तत्र समासान्तः अ इति प्रत्ययः वर्तते। यदि तु तत्र अकारान्तात् उपसर्गात् परः अप् इति भवति समासान्तः अप इति शब्दः, तर्हि तु तस्य विकल्पेन ईत्वं भवति इत्यर्थः। समीचीनं। किं कथयति मौले? प्रेपं प्रापम् इति। यद्यपि तत्र व्याख्याता एवं कथयति प्रेपं प्रापं, परन्तु मूले तावत् प्रेपं ततः अनन्तरं परेपम् इति वर्तते, ततः परं प्रापम् इति वर्तते, ततः परं परापम् इति वर्तते। अतः सः किं कुर्वन् अस्ति? आदौ व्याख्याता किं कुर्वन् अस्ति? प्रेपं प्रापम् अर्थात् इमानि यानि चत्वारि उदाहरणानि दत्तानि तत्र आदौ प्रथमं तृतीयं च साधयति। कुतः? मिथः सम्बन्धः वर्तते। तदनन्तरं द्वितीयं चतुर्थं च वदिष्यति। कः? व्याख्याता। अतः तं क्रमम् आश्रित्य, व्याख्यातुः क्रमम् आश्रित्य एव भवन्तः अवगच्छन्तु, विषयः स्पष्टः भविष्यति। भवतु। तर्हि प्रेपं कथं विग्रहः? प्रेपम् अपि च प्रापम् इत्यनयोः विग्रहः कथम् इति चेत् प्रगताः आपः यस्य इति विग्रहः। समीचीनं। प्रगताः आपः यस्य इति विग्रहे प्र अप् जस् इत्यवस्थायां तत्र नयोस्त्यर्थानां वाच्यो वाचोत्तरपदलोपः इत्यनेन सूत्रेण समासः वक्तव्यः, बहुव्रीहिः, एवं खलु? ततः प्रकृते प्र अपु इति स्थितिः लभ्यते। समासान्तः अच् प्रत्ययः क्रियते। प्र अप इति। प्र अप इत्यवस्थायां तत्र प्र इति अकारान्तः वर्तते, उपसर्गः। अतः तस्य अकारान्तस्य उपसर्गस्य तस्मात् अकारान्तात् उपसर्गात् परस्य अप इत्यस्य अकारस्य ईत्वम्। पर प्र ईप गुणः प्रेप सु अं प्रेपम् इति सिद्ध्यति। इदम् ईत्वं विकल्पेन इति कृत्वा पक्षे प्र अप इत्यनयोः सवर्णदीर्घः भवति। प्राप सु अं पूर्वरूपादिकं कृत्वा प्रापम् इति प्रयोगः सिद्धः भवति। समीचीनं। तर्हि नाम प्रगताः आपः
यस्य यत्र अगाधतया जलं भवति इति। प्रापमिति लुङ्लकारस्य तत्र प्र उपसर्गपूर्वकस्य आप्र्याप्तो इति धातोः क्रियापदमपि भवति। अतः तत्तु क्रियापदम्, इदं तु नामपदम् इत्यपि अस्माभिः तत्र ज्ञातव्यम्। अतः क्वचित् पद्यादिषु श्लेषकरणसमये कथयितुं शक्यते, अथवा तत्र रुचिकरः प्रयोगः कर्तुं शक्नुमः। प्रापं प्रापम् इति नाम प्रगताः आपः यस्य इति विग्रहे, नाम प्रापं यद्वर्तते तत्र प्रापम् अर्थात् प्राप्तवान् इति। अत्र अयं विषयः न मनोरञ्जनाय उक्तः, तावदेव। यदि भवन्तः पद्यादिरचने रुचिम् आवहन्ति तर्हि समीचीनम्। अवर्णान्तस्य उपसर्गस्य अवर्णान्तात् उपसर्गात् परस्य अपस्य विकल्पेन ईत्वस्य अन्यदुदाहरणं स्वीकरोति। अवर्णान्तम् अन्यम् उपसर्गं स्वीकृत्य परेपं कथं विग्रहः? परेपं परापम् इति रूपद्वयम् अस्माभिः उपत्साधनीयं। कथं विग्रहः? परागताः आपः यस्य, एवं रीत्या विग्रहः कृतः। तर्हि अत्रापि तदेव बहुव्रीहिः समासः कर्तव्यः। तत्र गतवार्तिके मया बहुव्रीहिः समासः नयोस्त्यर्थानाम् इत्यनेन उक्तश्चेत् तत् असङ्गतं। तत्र प्रादिभ्यो धातुजस्य वाच्यो वा चोत्रपदलोपः इति वा वक्तव्यम्, एवं खलु? तर्हि तत्र अपः इत्यस्य धातुजत्वं वर्तते इति तु द्रष्टव्यं। यद्यपि धातुजत्वमेव सर्वेषां शब्दानां भवति, धातुं विना यः कोऽपि शब्दः न तिष्ठति इति। अतः एव गता इत्यस्य लोपः अपि भविष्यति खलु, अन्यथा कष्टम्। अतः तेन वार्तिकेन अत्र बहुव्रीहिः समासः निर्वाह्यः इति मम भाति, भवतु नाम। तर्हि अग्रे किमवशिष्यते? परा अप् इति अवशिष्यते। समासान्तः प्रत्ययः केन? द्व्यन्तरूपसर्गेभ्योप ईत्। कुतः? नैव रिक्पूरब्धुः पथामा नक्षे इत्यनेन समासान्तः प्रत्ययः। तर्हि परा अप् अ, इदानीं द्व्यन्तरूपसर्गेभ्योप ईत् इत्यनेन सूत्रेण परा इति उपसर्गात् परः अस्ति अपशब्दः इति कृत्वा तस्य अकारस्य स्थाने ईत्वं विधीयते। अतः परा तत्र ईप इत्यवस्थायां गुणः, परेप सु अं परेपम् इति प्रयोगः सिद्ध्यति। पक्षे यत्र ईत्वं न भवति अवर्णान्ताद्वा इत्यनेन तत्र परा अप अनयोः सवर्णदीर्घः पराप, तर्हि सु अं परापम् इत्यपि प्रयोगः भवति इत्यर्थः। अतः परापं प्रापम् एवं रीत्या अपि क्रियापदमादाय अत्रापि प्रयोगः कर्तुं शक्यते। यद्यपि परापम् इति क्रियापदं नास्ति, परन्तु परापं प्रापम् इति पराप इति नामपदमादाय प्रापम् इति क्रियापदं योजयित्वा तत्र वाक्यं सन्दर्भानुसारम् अस्माभिः क्वचित् प्रयोक्तुं शक्यते इत्यर्थः। समीचीनम्। इति एतावत्पर्यन्तं रिक्पूरब्धूः पथामानक्षे इत्यस्मिन् सूत्रे अप् इति शब्दम् आदाय कश्चन कृतः विचारः। समीचीनम्। ततः अग्रे शब्दः वर्तते सूत्रे। धुर् इति शब्दः। पश्यन्तु, रिक् शब्दस्य उदाहरणानि दृष्टानि, शब्दसम्बद्धानि उदाहरणानि दृष्टानि, अप् इति शब्दसम्बद्धानि उदाहरणानि अत्र विस्तरेण चर्चितानि अस्माभिः एतावता। इदानीं धुर् इति शब्दः वर्तते अग्रिमः। धुर् इति शब्दसम्बद्धानि उदाहरणानि समासान्तानि इदानीम् अग्रे अवलोकनीयानि सन्ति। तत्र प्रयोगः साधनीयः वर्तते।
अनूपोदेशः इति। एवं किल? अनूपोदेशः इत्यत्र विग्रहः करिष्यते। अनुकूलाः आपः यस्मिन् इति विग्रहः करिष्यते। तर्हि तत्र अनु अप् इत्यवस्थायां तत्र अनु इति उपसर्गः भवति। इत्यवस्थायाम् अनु अप् इत्यवस्थायाम् अनु इति उपसर्गत्वात् परस्य अप इत्यस्य समासान्तोऽपि भवति। अप इत्यस्य अकारस्य ईत्वं प्राप्तं भवति। केन? द्व्यन्तरोपसर्गेभ्यो ईत्। परन्तु ईत्वं तत्र नापेक्षितं। तत्र दीर्घ ऊ इति आदेशः अपेक्षितः अ इति वर्णस्य स्थाने, अर्थात् ऊत्वम् अपेक्षितम्। अतः ईत्वस्य निवृत्त्यर्थं तत्र ऊत्वविधानम् इदानीम् आरभ्यते ग्रन्थकारेण। तदर्थं द्व्यन्तरोपसर्गेभ्योप ईति इति सूत्रस्य अपवादसूत्रम् उच्यते इदानीं। तदस्माभिः आदौ पठनीयं वर्तते। ततः परमेव वयं तत्र अनूप इति शब्दस्य सिद्धिं कुर्मः। अत्र एकः विषयः परिष्करणीयः। मया उक्तं धुर् शब्दस्य उदाहरणानि इदानीम् अग्रे आरभ्यन्ते नैव। इतोपि अप् इति शब्दस्य एकम् उदाहरणम् अवशिष्टं वर्तते। तद् किम्? अनूपः देशः। ततः परं धुर् शब्दस्य व्यवस्था अग्रे आरप्स्यते। तत्र तु ऊदनोर्देशे इत्यस्य सम्बन्धः नास्ति। अतः इतोपि अस्माकम् अप् इति शब्दसम्बद्धं यद् उदाहरणं वर्तते तद् अवशिष्टं वर्तते। अनूपः इति तत्रैव आदौ अस्माभिः विचारः कर्तव्यः वर्तते। अतः इदं मम परिष्कुर्वन्तु। भवतु नाम अनूपः देशः इत्यत्र मया उक्तमेव, नाम ईत्वं प्राप्तं भवति। तस्य ईत्वस्य बाधनाय ऊदनोर्देशे इति तत्र सूत्रम् इदानीम् अग्रे अपवादरूपं सूत्रम् उच्यते। ऊदनोर्देशे कथं विग्रहः इति चेत् ऊत् इति प्रथमाविभक्तेः एकवचनम् अस्ति। अनोः इति पञ्चमीविभक्तेः एकवचनम् अस्ति। देशे इति सप्तमीविभक्तेः तत्र एकवचनं भवति। तत्र द्व्यन्तरोपसर्गेभ्योप ईत् इत्यतः अप इति लुप्त तत्र लुप्तप्रथमाकं षष्ठ्यर्थे प्रथमा आसीत्। तत्र तत्पदम् अनुवर्तते। उत्तरपदे इत्यस्य तु अधिकारः वर्तते एव। व्याख्याता किं कथयति? ईत्वस्यापवादः, नाम गतसूत्रेण यद् ईत्वं विधीयते तस्य अयम् अपवादः। ऊत् स्यादिति सूत्रार्थं पश्यन्तु। अनः परस्य, अनोः परस्य, नाम अनु इति यः उपसर्गः तस्मात् परस्य अपस्य ऊत् स्यात् देशे, नाम देशे वाच्ये इति। तदपि स्मर्तव्यं। कस्यचन देशस्य आख्या गम्यमाना स्यात्। देशविशेषार्थे गम्यमाने एव अयम् ऊ अनुशब्दात् परस्य अपस्य अकारस्य ऊदादेशः। देशार्थः यत्र नास्ति तत्र तु न इति। समीचीनं। कथयति व्याख्याता आदेः परस्य इति ज्ञेयं, नाम आदेः परस्य इत्यनेन प्रकृते एषा व्यवस्था ज्ञातव्या इत्यर्थः। अग्रे कथयति, उदाहरति अनूपो देशः इति। एवं किल? तर्हि तत्र विग्रहः प्रदर्श्यते। अनुकूलाः आपः यस्मिन् इति विग्रहः न वा? तर्हि तत्र समासः प्रातिसंज्ञा अनुकूल इत्यस्य अनु इति गृह्यते।
प्रादिभ्यो धातुजस्य इत्यस्य इत्यनेन अपि समासः यदि कर्तव्यः तर्हि कूला इति अपगच्छति, अनु इति उपसर्गरूपमेव अवशिष्यते। समीचीनं। तर्हि अनु अप् इत्यवस्थायां समासान्तः अच् प्रत्ययः कर्तव्यः, तदेव कथयति अग्रे अप्रत्ययः, अचन अ इति प्रत्ययः। समीचीनम्। अतः अनु अप् अ, अनु अपा इति लभ्यते। अनु अप इत्यवस्थायां द्व्यन्तरूपसर्गेभ्योपि एतेन अपस्य अकारस्य ईत्वं प्राप्तं, परन्तु ऊदनोर्देशे ऊत् अनोः देशे, तर्हि अत्र अनु इत्यस्मात् परस्य अप इत्यस्य यः आवर्णः वर्तते तस्य आवर्णस्य स्थाने ऊत्वं भवति, दीर्घः ऊकारः भवति। अतः का स्थितिः लभ्यते? अनु ऊप, अनु ऊप इत्यवस्थायां सवर्णदीर्घः अनूप, तदेव कथयति अग्रे। अनूप इत्यत्र अग्रे भिन्नः विषयः वर्तते। अनूप इत्यत्र सस्यरूपविसर्गे अनूपः देशः इति प्रयोगः सिद्ध्यति। अतः देशे वाच्ये एषा व्यवस्था वर्तते। अग्रे कश्चन विचारः उच्यमानः वर्तते। अनूपः इत्यत्र ऊपः अवग्रहार्थं दीर्घोच्चारणम् इति भाष्यम्। एवं खलु? नाम तत्र ह्रस्व उकारेण अपि सिद्ध्यति स्म खलु। अनः परः ह्रस्वः उकारः यदि उच्यते ततः परमपि सवर्णदीर्घे सति अनूप इति प्रयोगः लभ्यते एव खलु। कुतः अत्र दीर्घः एव ऊत् इति उच्चारणीयं, गौरवं भवति खलु। ह्रस्वे उकारे उच्चारिते सति उदनोर्देशे इति उच्चारिते सति लाघवं खलु भवति। अतः कुतः दीर्घोच्चारणम् इति चेत् तत्र दीर्घोच्चारणस्य प्रयोजनं किञ्चन उक्तं। किम्? अनूप इत्यत्र ऊपः अवग्रहार्थं, नाम ऊप् यः वर्तते तस्य अवग्रहार्थं दीर्घोच्चारणमिति भाष्यम्। नाम तत्र अनु ऊप अनयोः मध्ये तत्र कश्चन अवग्रहः भवतु, तदर्थं दीर्घोच्चारणं क्रियते। वेदादिषु तथा व्यवस्था स्यात्, अवग्रह विषय व्यवस्था। अतः सः अवग्रहः अत्र दीर्घोच्चारण सामर्थ्यात् लभ्यते इति भाष्ये उक्तम् अस्ति। अग्रे किं कथयति? बभृचास्तु अनूपो गोमान् गोभिः इत्यत्र न अवगृह्णन्ति। बभृचाः ये वर्तन्ते वैदिकाः ते अनूपो गोमान् इत्यत्र अवग्रहं न कुर्वन्ति। अवग्रहम् अकृत्वैव ते पाठं कुर्वन्ति इत्यर्थः इति एषः कथयन् अस्ति। भाष्ये तत्र अवग्रहः भवतु इति ऊपः तत्र ऊपः यः वर्तते ततः पूर्वम् अवग्रहविधानं भवतु इति तदर्थम् अत्र दीर्घोच्चारणं कृतं वर्तते। इदानीं तत्र दीर्घोच्चारणे सति विधानं कथं भवति, केन भवति, कः तत्र नियमः इति तु अस्माकं कदाचित् स्वरवैदिकप्रकरणयोः स्पष्टः स्यात् विषयः। सद्यः तु भाष्यस्थं प्रयोजनम् आदाय तत्र अस्माभिः बुद्धिं कृत्वा स्थातव्यं व्याख्यातुः अनुसारं। विशेषेण एतद् सम्बन्धिनी व्यवस्था कदाचित् वैदिके प्रकरणे स्यात्। तत्रापि यदि न स्यात् तर्हि अस्माभिः तत्र वैदिकी व्यवस्था अपि ज्ञातव्या, स्वरव्यवस्था। प्रातिशाख्यादीन् ग्रन्थान् दृष्ट्वा तद् वयम् इतोपि विस्तरेण ज्ञातुं शक्नुमः। अवग्रहादिव्यवस्था च ज्ञातव्या इत्यर्थः। भवतु नाम अग्रे कथयति। तदेवं ऋक्पूरब्धूः इति सूत्रगतः अपशब्दः प्रपञ्चितः। सत्यम्। अधुना अत्र आगत्य अपशब्दविषये, नाम अप इति जलार्थशब्दः, चिन्तनं समाप्तं भवति। इतः परम् इदानीम् अग्रे धूर्शब्दमादाय अथवा धुर् इति शब्दमादाय तत्र उदाहरणानि प्रस्तौष्यन्ते इत्यर्थः।
समीचीनम्। अतः कथयति अग्रे, किं कथयति? अथ धूर्शब्दान्तस्योदाहरति राजधुरिति राजधुरेति इति वक्तव्यं। तत्र मूले कश्चन टङ्कणदोषः जातः वर्तते, अतः तत् सम्यक् कुर्वन्तु। राजधुरति इति जातम् अस्ति, राजधुरति न राजधुरेति इति तत्र अङ्कन्या एकारं स्थापयन्तु रेफस्य उपरि। भवतु। तर्हि कथं विग्रहः इति चेत् राज्ञः धूः इत्येवं रीत्या विग्रहः। षष्ठी समासः भवति, आदौ अलौकिकविग्रहः दर्शनीयः। राजन् ङस् धुर् सु, षष्ठी इत्यनेन समासः, प्रातिपदिकसंज्ञा सुबुलुक्। राजन् धुर्, राजन् धुर् इत्यस्मिन् विग्रहे टिक्पूरब्धूः पथामान् अक्षे इत्यनेन सूत्रेण समासान्तः अ इति प्रत्ययः क्रियते। अतः राजन् धुरा नलोपः प्रातिपदिकान्तस्य राजधुरा, परवल्लिङ्गं द्वन्द्वं तत्पुरुषयोः इति कृत्वा प्रकृते धुर्शब्दः स्त्रीलिङ्गे इति कृत्वा राजधुर् इत्यस्मात् शब्दात् अपि तत्र स्त्रीलिङ्गप्रत्ययः एव भवति, नाम स्त्रीलिङ्गत्वमेव अस्य पदस्य भवति। अतः राजधुरा इत्यस्मात् टाप्, ततः राजधुर आ मेलनेन राजधुरा इति प्रयोगः सिद्ध्यति। अग्रे कथयति, धूर्शब्दः अत्र राज्ये लाक्षणिकः, नाम राजधुरा इत्यत्र अस्य अर्थः कः? न राज्ञः राज्यम् इत्यर्थः, लाक्षणिकः सः वर्तते। कदाचित् व्युत्पत्तिगतः नापि स्यात्, लाक्षणिकः राजधुरा नाम राज्यम् इति, राज्ञः राज्यं, राज्ञः प्रशास्यम्। अग्रे कथयति अकारप्रत्ययः परवल्लिङ्गम् इति स्त्रीत्वं, तदस्माभिः सर्वं चर्चितं, टाप् भवति इत्यपि सर्वं चर्चितं। भवतु। तत्र कश्चन निषेधः सूत्रे उक्तः भवद्भिः स्मर्येत इति अहं भावयामि। कोऽयन्निषेधः उक्तः इति चेत् तत् पश्यन्तु। अनक्षे, तस्य सम्बन्धः धुर् इति शब्देन सह एव भवति इत्यपि अस्माभिः पूर्वं व्याख्याने पठितं। तस्य च अर्थः कः कृतः? अक्षेयाः धूः तदन्तस्य तु न, नाम अक्षार्थे प्रयुक्ता या धूः अथवा प्रयुक्तः यः शब्दः, तस्य तु समासान्तः अ इति प्रत्ययः न भवति। कथयति अक्षेत्विति, मूले उक्तं खलु राजधुरा इति उदाहरणानन्तरम् उक्तं किम्? अक्षेतु, अक्षेत्विति कथयति अग्रे, स्मारयति। अक्षसम्बन्धिनी या धूः तदन्तात् अकारप्रत्ययो न इति सूत्रार्थः खलु पठितः आसीत् अस्माभिः। अतः तस्य निषेधस्य अत्रापि चर्चा कर्तव्या इत्यर्थः। समीचीनम्। अतः तत्र अक्षो नाम कः इत्यपि यदा ज्ञास्यते, ततः परमेव अक्षसम्बन्धिनी धूः का भवति इति खलु अर्थः स्पष्टः भविष्यति। अतः अक्षधूः इत्यस्मिन् उदाहरणे तत्र अक्षो नाम कः तद्विषये स्पष्टता क्रियते। कथयति अक्षो नाम रथावयवदण्डविशेषः। आधुनिक आङ्ग्लभाषायां यदि कथनीयम् एक्सेल् इति भवतु, अत्रत्यं प्रसङ्गम् अवगत्य एक्सेल् इत्यस्यापि अर्थः स्पष्टः भविष्यति, अक्ष इत्यस्यापि अर्थः स्पष्टः भविष्यति। अक्षसम्बन्धिनी धूः का भवति इत्यपि स्पष्टता अस्माकं भविष्यति। तर्हि किं कथयति? अक्षो नाम रथावयवदण्डविशेषः। समीचीनम्।
यत् अग्रयोः, यदग्रयोः नाम ययोः अग्रयोः, यदग्रयोः चक्रे आसज्येते, यत् इति द्विवचनेन एकवचने एव ग्राह्यः, स च कः ग्राह्यः, यद् इति शब्देन अक्षः इत्येव ग्राह्यः। यदग्रयोः नाम यस्य अग्रयोः, यस्य कस्य, यस्य रथावयवदण्डविशेषस्य अग्रयोः नाम अग्रभागयोः, चिन्तयन्तु एकः दण्डः वर्तते, तस्य द्वौ अग्रभागौ भवतः, वामतः एकः अस्ति दक्षिणतः एकः अस्ति इति चिन्तयन्तु। तर्हि यदग्रयोः चक्रे आसज्येते नाम द्वे चक्रे ये भवतः ते चक्रे आसज्येते नाम चक्रे स्थाप्येते अथवा योज्येते, ते चक्रे रथस्य वा स्यातां, शकटस्य वा स्याताम्, अथवा कस्यापि वाहनविशेषस्य स्यातान् नाम। एवं खलु। तस्य अक्षस्य, तर्हि अक्षः ज्ञातः, अक्षः नाम तादृशः रथावयवदण्डविशेषः, अत्र रथविषये एव उच्यमानं वर्तते, परन्तु शकटादिषु अपि तद्भवति। अतः सः दण्डविशेषः, सः पूर्वं काष्ठस्य भवति स्म, अद्यत्वे तु लौहस्य भवति रेलयानादिषु। अतः तस्य अग्रभागे ते द्वे चक्रे आसज्येते नाम ते द्वे चक्रे स्थाप्येते इति, यस्य दण्डविशेषस्य अग्रभागयोः सः भवति अक्षः। समीचीनम्। अग्रे कथयति तस्य अक्षस्य अग्रं धूः, नाम तस्य अक्षस्य यः अग्रभागः वर्तते सः अग्रभागः अत्र धूः इत्युच्यते। समीचीनम्। अतः अक्षधूः इत्यत्र प्रयुक्तः यः धुर् इति शब्दः वर्तते, सः शब्दः अक्षसम्बन्धी धुर् शब्दः वर्तते। अक्षसम्बन्धिनी या धूः तदन्तात् अप्रत्ययः न भवति इति तत्र निषेधः उक्तः वर्तते सूत्रे अनक्षे इति। तेन अयम् अर्थः ज्ञायते। कः अर्थः ज्ञायते? अक्षसम्बन्धिनी या धूः तदन्तात् अप्रत्ययः न भवति। प्रकृते अस्माभिः या धूः ज्ञाता नाम रथावयवदण्डविशेषः, तयोः अग्रभागः यः भवति सः धूः इत्युच्यते। यत्र रथस्य चक्रयोः तत्र आबन्धनम् अथवा रथस्य चक्रे यत्र आसज्येते नाम बध्येते अथवा स्थाप्येते इति। तर्हि अत्र धुर् इति शब्दः अक्षसम्बन्धी वर्तते इति कृत्वा, यद्यपि धुरन्तः अयं शब्दः अङ्गीकुर्मः, परन्तु अक्षसम्बन्धी अयं शब्दः इति कृत्वा तत्र अनक्षे इति निषेधवशात् अस्मात् धुरन्तात् अ इति प्रत्ययः न भवति। समीचीनम्। अतः अक्षस्य धूः इत्येव विग्रहः, परन्तु अक्षसम्बन्धिनी एषा धूः इति कृत्वा समासान्तः प्रत्ययः न भवति। तर्हि समासान्तप्रत्ययाभावे षष्ठीसमासे प्रातिसंज्ञायां सुब्लुकि अक्षधुर् इति शब्दे सति सुप्रत्ययः आयाति। तत्र र्वोरुपधाया दीर्घ इकः इत्यनेन धुर् इत्यत्र यः उपधावर्णः भवति तस्य दीर्घः भवति उ इत्यस्य। अक्षधूर् सु हल्ङ्यादेन सोर्लोपः भवति, रेफस्य विसर्गः भवति, अक्षधूः इति प्रयोगः सिद्ध्यति इत्यर्थः। समीचीनम्। अतः एवं रीत्या तत्र अप्रत्ययः धुर्शब्दविषये किञ्चित् विचिन्त्य जागरूकतया च कर्तव्यः। तत्र शब्दगतः अर्थः परिशीलनीयः। किम् अत्र धुर्शब्दः यः प्रयुक्तः सः अक्षसम्बन्धी अस्ति वा इति खलु। अतः राजधुरा इत्यत्र तथा नासीत्। राजधुरा इत्यत्र तु धुर्शब्दः तत्र
राज्ये लाक्षणिकः स्वीक्रियते, नाम राज्यार्थे तत्र स्वीक्रियते इति कृत्वा तत्र अनक्षे इति निषेधः न प्रवर्तते। तत्र समासान्तः अ इति प्रत्ययः भवति, तस्माच्च टाप् प्रत्ययोऽपि भवति इति। समीचीनम्। अग्रे कथयति, अनेन अक्षे समासार्थे धुरो नाकारप्रत्ययः इति व्याख्याने अत्र निषेधो न स्यादिति सूचितम् इति। अनेन अनेन नाम अक्षधूः इति उदाहरणप्रदर्शनेन, अपि च अक्षसम्बन्धिनी या धूः तदन्तात् अप्रत्ययः न इति एतादृश अर्थकरणेन, इति एतादृश अर्थ अवगमनेन अक्षे समासार्थे खलु धुरः नाकारप्रत्ययः, नाम तादृशः समासः यदर्थम् अक्षशब्दस्य अपेक्षा भवति, तादृशे समासार्थे अक्षे, तत्र अक्षे परतः तत्र सप्तमी अपि अस्ति खलु, धुर् इति शब्दस्य अकार इति प्रत्ययः न भवति इति यदि व्याख्यानं क्रियेत तर्हि तु निषेधः न स्यात्, तर्हि तु अप् इत्यस्य निषेधः एव न स्यात्। परन्तु यदा अत्र अक्षसम्बन्धिनी या धूः तदन्तात् अकारप्रत्ययः भवति इत्येव यदा अनक्षे इत्यस्य अर्थः अवगम्यते, तदा एव अत्र समासान्त अप्रत्ययस्य निषेधः भवति इति। अक्षसम्बन्धिनी धूः इति एकः विषयः, अक्षे समासार्थे तत्र धुरः नाकारप्रत्ययः, धुरः अकारप्रत्ययः न इति एकः भिन्नः अर्थः वर्तते। नाम अक्षार्थे प्रयुक्ता या धूः तदन्तात् अकारप्रत्ययः न इति अर्थः न स्वीकर्तव्यः। कुतः? यथा अक्षः अस्ति भिन्नः, धुर् अस्ति भिन्ना। अक्षः तु समग्रः अपि दण्डविशेषः, परन्तु तस्य दण्डविशेषस्य अग्रभागौ यौ वर्तेते, अथवा तस्य अक्षस्य अग्रं यद् वर्तते सः धुः वर्तते, सः उच्यते सा धूः भवति इति। समग्रः अक्षः भिन्नः, धुर् शब्दः भिन्नः, अतः अक्षे समासार्थे धुर् नाम अक्षार्थे यः धुर् इति अस्ति तस्मात् अकारप्रत्ययः न इति तु अर्थः अत्र न ग्राह्यः। परन्तु अक्षसम्बन्धिनी या धूः तदन्तात् अकारप्रत्ययो न भवति इत्येव अर्थः तत्र ग्राह्यः इति। अक्षधूः इति उदाहरणदानेन इदम् अपि सूचितं, केन? मूलकृता ग्रन्थकारेण इत्यर्थः। समीचीनम्। इदानीम् एतादृशे अक्षार्थे एतादृशी अक्षसम्बन्धिनी या धूः वर्तते तदन्तात् अप्रत्ययस्य निषेधस्य उदाहरणान्तरम् उच्यमानं वर्तते अग्रे। तत् किं? दृढधूरक्षः इति। कथं विग्रहः? दृढाधूर्यस्य इति विग्रहः। बहुव्रीहि समासः, प्रातिपदिकसंज्ञा सुब्लुक्। दृढा धुर् समासान्तः अप्रत्ययः तु न भवति, अतः दृढः धुर् पुंवद्भावः भवति। दृढः इत्यस्य स्थाने दृढ इति भवति। स्त्रियाः पुंसकादनों समानाधिकरणे स्त्रियामपूर्णे प्रियादिषु इति। अतः दृढ इत्यवस्थायां तत्र समासान्तः प्रत्ययः निषेधवशात् न भवति। कुतः? अत्र या धुर् प्रयुक्ता वर्तते सा अक्षसम्बन्धिनी इति वर्तते। अक्षसम्बन्धिनी या धूः तदन्तात् अप्रत्ययः न भवति। अतः अक्षसम्बन्धिनी एषा धूः वर्तते इति कृत्वा प्रकृते धुरशब्दान्तात् समासान्तः प्रत्ययः न भवति। अतः दृढधूः इति पूर्ववदेव सिद्धिः वर्तते। र्वोर्वुदः या दीर्घ इकः इत्यनेन उकारस्य दीर्घः भवति, सोर्लोपः भवति, रेफस्य विसर्गत्वं लभ्यते। दृढधूः इति प्रयोगः सिद्ध्यति इत्यर्थः। समीचीनम्। अग्रे कथयति व्याख्याता,
एतेन पूर्वपदे धुरो नाकारप्रत्ययः इति व्याख्याने अत्र निषेधो न स्यात् इति सूचितम्। नाम पूर्वपदे धुरः नाकारप्रत्ययः, एतेन अक्षे पूर्वपदे धुरो नाकारप्रत्ययः, नाम अक्षपूर्वपदम् एव अपेक्षितं, यथा अक्षधूः इत्यत्र पठितम्, अक्षपूर्वपदम् एव अपेक्षितं, ततः परः धुरशब्दः चेत् एव तत्र अकारप्रत्ययस्य निषेधः इति सूत्रार्थः न, इति व्याख्यानं नावगन्तव्यं कस्य अनक्षे इति सूत्रे विद्यमानस्य पदस्य। तथा यदि व्याख्यानं क्रियते तर्हि तु अत्र निषेधः एव न स्यात्। कुतः? यतः धुरशब्दात् पूर्वम् अत्र अक्षशब्दः नास्ति, अत्र तु धुरशब्दात् पूर्वं दृढ इति शब्दः वर्तते। अतः तादृशम् अपि व्याख्यानम् अत्र न स्वीकर्तव्यम् इति दृढधूः इति उदाहरणदानेन तदपि सूचितं ग्रन्थकारेण। अतः अक्षसम्बन्धिनी या धूः इत्येव यदा अर्थः तत्र स्वीक्रियते, तदन्तात् अप्रत्ययः न इति एव आहत्य यदा अर्थः स्वीक्रियते तदा अक्षधूः इत्यपि सिद्ध्यति, दृढधूः इत्यपि सिद्ध्यति। अतः अक्षशब्दः तत्र अन्तर्भूतः एव भवतु समासे इति नियमः नास्ति। अक्षसम्बन्धिनी धूः या वर्तते सा एव अपेक्षिता, तावदेव। समीचीनं। कथयति तदेवं रिक्पूः इति सूत्रे धूर्शब्दः प्रपञ्चितः। नाम एतावत्पर्यन्तं धुर् इति शब्दमादाय व्याख्यानं कृतं ग्रन्थकारेण। इतः परम् अन्येपि शब्दाः अवशिष्टाः वर्तन्ते। अन्तिमः एव अवशिष्टः वर्तते पथिन् इति। तत् विषये विशिष्टा व्यवस्था अग्रे अस्माभिः ज्ञातव्या वर्तते। अतः अद्यतनपाठः अत्रैव उपसंह्रियते। भवन्तः अत्र चिन्तनं कुर्युः इति विश्वसिमि। अग्रिमं विषयम् अग्रिमे पाठे पठिष्यामः। एवञ्च एतावता सर्वसमासान्तप्रकरणस्य द्वितीयः एषः पाठः सम्पन्नः भवति। सर्वेभ्यः श्रोतृभ्यः नमः। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। भवतु शुभदिनम्।